अर्जुनस्य हृदय दौर्बल्यं मोहः विषादः कर्तव्यविमूढता च एतत् सर्वं दूरीकर्तुं स्वयं श्रीकृष्ण भगवान् तस्मै भगवद्गीताम् उपदिष्टवान्। केवलम् अर्जुनस्य कृते न, अपि तु सकलमानवानां कल्याणम् उद्दिश्य एषः शाश्वतः उपदेशः प्रदत्तः। भगवान् श्रीकृष्णः साक्षात् व्यक्तपरमात्मा स्वरूपेण अस्मिन् भगवद्गीता योगशास्त्रे जीवनस्य धर्मस्य कर्मणः ज्ञानस्य भक्तेः च गूढतमं रहस्यं प्रकाशितवान्। इदं केवलं युद्धभूमौ दत्तम् उपदेशं न, अपि तु समग्र मानवजातिं प्रति शाश्वतं धर्ममार्गदर्शकमस्ति। भगवद्गीता श्रवणेन वा अध्ययनेन मननेन च यद् दुर्बलमोहगुणं मानवेषु विद्यते तत् निश्चयेन नश्यति। मोहग्रस्तं चित्तं स्पष्टतां प्राप्नोति, विवेकः जागर्ति, इन्द्रियसुखेषु आसक्तिः क्षीणायते, स्वस्य स्वरूपस्य परमात्मनः स्वरूपस्य च ज्ञानम् उदेति। अनेनैव मानवः सत्यज्ञानं सिद्ध्यति। सत्यज्ञानं नाम केवलं पुस्तकस्थज्ञानं न, अपि तु आत्मानुभूतिः, ब्रह्मानुभूतिः, सृष्टिरहस्यं च। भगवद्गीता एतादृशं सम्यक् ज्ञानं प्रददाति यत् मनुष्ये जीवनस्य सकलानि सन्दिग्धानि नाशयित्वा शाश्वतीं शान्तिम् आनन्दं च प्रयच्छति। सारांशतः भगवद्गीता मानवस्य आन्तरिकशक्तिं जागरयति, धर्ममार्गदर्शनं करोति, मोक्षप्राप्तये च मार्गं प्रदर्शयति। एतत् अद्भुतं ग्रन्थरत्नं समग्रमानवता कृते परमोत्तमः उपहारः अस्ति।